यथा चतुर्भिः कनकं परीक्षते निघर्षण छेदन तापताड़नैः तथा चतुर्भिः पुरुषः परीक्षते श्रुतेन शीलेन गुणेन कर्मणा। यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि निरस्तपादपे देशे हेरण्डोऽपी द्रुमायते। यदा किञ्चिज्ञोऽहं द्विप इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः। यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। तावद्भयाद्धिभेतव्यम् यावद्भयमनागतम् आगतं तु भयं वीक्ष्य नरः कुर्याद्यथोचितम्। उत्तमो नातिवक्ता स्यादधमो बहुभाषते सुवर्णेन ध्वनिस्तादृग्यादृक्कास्ये प्रजायते। यादृशं वपते बीजं क्षेत्रमासाद्यकर्षकः सुकृते दुष्कृते वापि तादृशं लभते फलम्।